पुष्पृतं दीप्तमनेकवर्णं व्याक्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यदतिन्तरात्मा धृतिं न विन्दामि समं च विष्णो द्रंष्ट्राकरालानि न चिह्नानि सन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा हमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनीपालसङ्गै भीष्मद्रोणः सोतपुत्रस्तदासौ सहस्मदीयैरपि योधमुख्यै वर्माणा विसन्ते दष्ट्राकरालानि भयानकानि समुद्रभीमाभिमुखा द्रवन्ति तदा तवामि नरलोकवीराः विसन्ति वक्त्राण्यभिविज्वलन्ति ज्वलनं पतङ्गाः विसन्ति नासाय समृद्धवेगाः तदैव नासाय विसन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः समतात् लोकान् समग्रान् वदन् तेजोभिरापूर्वजगत्समग्रं वासस्तवोग्राः प्रतिपन्ति विष्णो श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः निहिताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयन्द्रदं च कर्णं तदान्यानपि योधवीरान् मया तास्त्वं जहमाव्यदिष्टाः युद्धस्य जेतासि रणे सपत्नान् नमस्कृत्वा भूय एवाह कृष्णं जगद्गतभीतभीतप्रणम्य अर्जुनवाचास्ताने ऋषिकेश तव प्रकीर्त्या जगद्बृहस्यात्यनुरज्यते च रक्षांसि भीमानि दिशो द्रवन्ति सर्वे समस्यन्ति सिद्धसङ्घाः अनन्तदेवेश जगन्निवास त्वमक्षरं सदन्तरं त्वमादिदेवः पुरुषः पुराणः विश्वस्य परं निदानम् मा त्वया ततं विश्वमनन्तरूपा नमो नमस्ते नमः पुरस्तादपृष्ठस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वम् कृष्ण ये यादवंशकेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि विहारसय्यासनभोजनेषु एकोदवाप्यच्युत तत्समक्षं तत्स्यामयि त्वामहमप्रेयम् तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमे समीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रिया हरसि देव सोढुम् किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन चस्मूर्ते मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न द्रष्टुपूर्वं न च क्रियाभिर्न तपोभिर्गुरुग्रैः एवं रूपः सख्यम् अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा
वैदेवस्तदोक्त्या स्वकं रूपं दर्शयामास भूयः सुवेदमेनं भूत्वा पुनः स्वं यशपूर्णमात्मा इदानीमस्मि संवृत्तः सचेतसकृतिगतः श्रीभगवानुवाच स्वदर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः अहमेवं विदोर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप भक्ता सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डव स श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपसन्दर्शनयोगो नाम एकादशोऽध्यायः श्रीकृष्णार्पणमस्तु सर्वयत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवश्चैव किमुर्वत सञ्जयः ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अन्ता सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः।